श्री गणेशाय नमः। अथ श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवान् देवदेवेशा लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचम् यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदिति वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचम् सर्वकामदम्। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालम् वा ये पठन्ति सदा नराः तेषाम् क्वापि भयम् नास्ति सङ्ग्रामे सङ्कटे गिरौ। भूतवेतालदक्षोभिर्ग्रहैश्चापि न बाध्यते। इदम् कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः। यथेदम् कवचम् देवी दुर्लभम् भुवि मानवैः। गोपनीयाम् प्रयत्नेन नाद्येयम् यस्य कस्यचित्। तौ प्रेत्या महेशानि कवचम् कथ्यते भूतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दसो विघ्नेशो देवता प्रकीर्तिता। गम् बीजाम् शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। गणेशो मे शिरः पातु भालम् पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णश्रुतिम् मम। कपोलो गणनाथस्तु घ्राणम् गन्धर्वपूजितः। मुखम् मे सुमुखः पातु चिबुकम् गिरिजासुतः। जिह्वाम् पातु गणक्रीडो दन्तान् लक्षदुर्मुखः। वाचम् विनायकः पातु कष्टम् पातु महोत्कटः। स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयम् मे गणपतिरुदरम् मे महोदरः। नाभिगम्भीर हृदयः पृष्ठम् पातु सुरप्रियः। कटिम् मे विकटः पातु गुह्यम् मे गुहि पूजितः। उरु मे पातु कौमारम् जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः। चरणो दुर्जयः पातुर्साङ्गम् गणनायकः। आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठितः। दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः। प्राच्याम् रक्षतु मा नित्यम् चिन्तामणिविनायकः। आग्नेयाम् वक्रतुण्डो मे दक्षिणस्यामुमाश्रुतः। नैऋत्याम् सर्वविघ्नेशः पातु नित्यम् गणेश्वरः। प्रतीचाम् सिद्धिदः पातु वायव्याम् गजकर्णकः। कौवेर्याम् सर्वसिद्धीशः ईशान्यामीशनन्दनः। ऊर्ध्वम् विनायकः पातु अधो मूषकवाहनः। दिवा गोक्षीरधवलः पातु नित्यम् गजाननः। रात्रौ पातु गणक्रीडः सन्ध्यो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु माम् सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यम् गजाननः। सत्त्वम् रजस्तमो वाचम् बुद्धिम् ज्ञानम् स्मृतिम् दयाम्। धर्मचतुर्विधम् लक्ष्मीम् लज्जाम् कीर्तिम् कुलम् वपुः। धनम् धान्यम् गृहम् दारान् पौत्रान् सखीस्तथा। एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः।
सिद्धिदां कीर्तिदां देवी पठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तश्च दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापि विनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथम् तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षा मारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडा निवारणम् सर्वशत्रुक्षयकरं सर्वापत्ति निवारणम् धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघ्नैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिर्वद्धार्येद्यो नरः शुचिः एकबाहु शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन् महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च। श्री गणेशाय नमः। अथ श्री गणेश हृदय कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति सङ्ग्रामे सङ्कटे गिरौ। भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेद्गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानम् रक्ताम्भोजस्वरूपं लसदरुढं सरोजाधिरूढं त्रिनेत्रं
पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचां गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गं मे गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्याम् उमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्याम् ईशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवी ग्रहपीडा निवारणं
सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैः अभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदां पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ओम श्री गणेशाय नमः। अथ एकदंत स्तुतेः। नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदांत गोचरं तद्गैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् त्वद्दर्शनेन हेरम्ब कीर्तिकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्ते भावसमन्विताः पूजयित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे चाभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वैतोभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात् परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हरत्रे करत्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शनसुधापानाद् धत्तं मे भ्रान्तिजं महात् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्दृष्टे गणनायक शान्तिदं योगमासाद्य प्रसादात्ते न संशयः भक्तिं देहि गणाधीश परा त्वत्पादपद्मयोः कुरु मां गणपत्यं त्वं प्रेमयुक्तं च ते पदे इत्युक्त्वा विररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला। एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भोक्ते मोक्ते प्रदायकम् इत्युक्त्वा तस्य हृदये ययो लीलो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयम् इत्याख्यानं नारदीयं
कथितं ते प्रजापते शृणुयाद्य पठेद्वायाः सोऽपि सद्गतिमापनुयात्। ॐ श्री गणेशाय नमः। अथ श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवान् देवदेवेशा लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचम् यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदिति वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचम् सर्वकामदम्। यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालम् वा ये पठन्ति सदा नराः तेषाम् क्वापि भयम् नास्ति सङ्ग्रामे सङ्कटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदम् कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः। यदेदम् कवचम् देवी दुर्लभम् भुवि मानवैः। गोपनीयाम् प्रयत्नेन नाद्येयम् यस्य कस्यचित्। तौ प्रेत्या महेशानि कवचम् कथते भूतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। त्रिष्टुप्छन्दसो विघ्नेशो देवता प्रकीर्तिता। गम् बीजाम् शक्तिरोङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। गणेशो मे शिरः पातु भालम् पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णश्रुतिम् मम। कपोलो गणनाथस्तु घ्राणाम् गन्धर्वपूजितः। मुखम् मे सुमुखः पातु चिबुकाम् गिरिजासुतः। जिह्वाम् पातु गणक्रीडो दन्तान् लक्षदुर्मुखः। वाचाम् विनायकः पातु कष्टाम् पातु महोत्कटः। स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तो रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयम् मे गणपतिरुदरम् मे महोदरः। नाभिगम्भीरहृदयः पृष्ठम् पातु सुरप्रियः। कटिम् मे विकटः पातु गुह्यम् मे गुहि पूजितः। उरु मे पातु कौमारम् जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः। चरणो दुर्जयः पातुर्साङ्गम् गणनायकः। आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठितः। दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः। प्राचाम् रक्षतु मां नित्यम् चिन्तामणिविनायकः। आग्नेयाम् वक्रतुण्डो मे दक्षिणस्यामुमाश्रुतः। नैऋत्याम् सर्वविघ्नेशः पातु नित्यम् गणेश्वरः। प्रतीचाम् सिद्धिदः पातु वायव्याम् गजकर्णकः। कौवेर्याम् सर्वसिद्धीशः ईशान्यामीशनन्दनः। ऊर्ध्वम् विनायकः पातु अधो मूषकवाहनः। दिवा गोक्षीरधवलः पातु नित्यम् गजाननः। रात्रौ पातु गणक्रीडः सन्ध्यो सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यम् गजाननः। सत्त्वम् रजस्तमो वाचम् बुद्धिम् ज्ञानम् स्मृतिम् दयाम्। धर्मचतुर्विधम् लक्ष्मीम् लज्जाम् कीर्तिम् कुलम् वपुः।
धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी पठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापि विनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथम् तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षा मारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडा निवारणम् सर्वशत्रुक्षयकरं सर्वापत्ति निवारणम् धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघ्नैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिर्वद्धार्येद्यो नरः शुचिः एकबाहु शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन् महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च। श्री गणेशाय नमः। अथ श्री गणेश हृदय कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति सङ्ग्रामे सङ्कटे गिरौ। भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः।
ध्यानम् रक्ताम्भोजस्वरूपम् लसदरुणम् सरोजाधिरूढम् त्रिनेत्रम् पाशम् चैवाङ्कुशम् वा वरदम् अभयदम् बाहुभिर्धारयन्तम् शक्त्या युक्तम् गजास्यम् पृथुतरजठरम् नागयज्ञोपवीतम् देवम् चन्द्रार्धचूडम् सकलभयहरम् विघ्नराजम् नमामि। कवचाम् गणेशो मे शिरः पातु फालम् पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणम् गन्धर्वपूजितः मुखम् मे सुमुखः पातु चिबुकम् गिरिजासुतः जिह्वाम् पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचम् विनायकः पातु कण्ठम् पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयम् मे गणपतिः उदरम् मे महोदरः नाभिम् गम्भीरहृदयो पृष्ठम् पातु सुरप्रियः कटिम् मे विकटः पातु गुह्यम् मे गुहपूजितः ऊरू मे पातु कौमारम् जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गम् मे गणनायकः आमोदो मे क्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्याम् रक्षतु माम् नित्यम् चिन्तामणिविनायकः आग्नेयाम् वक्रतुण्डो मे दक्षिणस्याम् उमासुतः नैऋत्याम् सर्वविघ्नेशो पातु नित्यम् गणेश्वरः प्रतीच्याम् सिद्धिदः पातु वायव्याम् गजकर्णकः कौबेर्याम् सर्वसिद्धीशो ईशान्याम् ईशनन्दनः ऊर्ध्वम् विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यम् गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु माम् सदा ग्रहभूतपिशाचेभ्यो पातु नित्यम् गणेश्वरः सत्त्वम् रजस्तमो वाचम् बुद्धिम् ज्ञानम् स्मृतिम् दयाम् धर्मम् चतुर्विधम् लक्ष्मीम् लज्जाम् कीर्तिम् कुलम् वपुः धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदः कीर्तिदम् देवी प्रपठेन्नियतः शुचिः एककालम् द्विकालम् वा त्रिकालम् वापि भक्तितः न तस्य दुर्लभम् किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यम् यम् कामयते मर्त्यः सुदुर्लभमनोरथम् तम् तम् प्राप्नोति सकलम् षड्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनम् वशम् स्मरणादेव जायन्ते
नात्र कार्या विचारणा सर्वविघ्नहरे देवी ग्रहपीडा निवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैः अभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदां पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। ॐ श्री गणेशाय नमः। अथ एकदन्तस्तुतेः। नारद उवाच नमामि गणनाथं तं सर्वविघ्नविनाशिनं वेदान्तगोचरं तद्गैर्गम्यं ब्रह्मैव संस्थितं मनोवाणी विहीनं नो मनोवाणीमयं न च ब्रह्मेशानं कथं स्तौमि सिद्धिबुद्धिपतिं परम् त्वद्दर्शनेन हेरम्ब कीर्तिकृत्योऽहमञ्जसा इत्युक्त्वा पूजयामास भक्ते भावसमन्विताः पूजयित्वा गणेशानं पुनस्तुष्टाव नारदः रोमाञ्चितशरीरोऽसौ भावयुक्तो महामुनिः नमो नमो गणेशाय विघ्नराजाय ते नमः भक्तानां विघ्नहन्त्रे चाभक्तानां विघ्नकारिणे अमेयमायया चैव संयुक्ताय नमो नमः योगरूपाय वै तोभ्यं योगिभ्यो मोहदायते विनायकाय सर्वेश नमश्चिन्तामणे नमः अनन्तमहिमाधार नमस्ते चन्द्रमौलये एकदन्ताय देवाय मायेभ्यो मोहदायते नमो नमः परेशाय परात् परतमायते निर्गुणाय नमस्तुभ्यं गुणाकाराय साक्षिणे महाखुवाहनायैव मूषकध्वजधारिणे अनादये नमस्तुभ्यं ज्येष्ठराजाय दुण्डये हरत्रे करत्रे सदा पात्रे नानाभेदमयाय च त्वद्दर्शनसुधापानाद् धत्तं मे भ्रान्तिजं महात् मरणं भिन्नभावाख्यं गणेशोऽहं कृतस्त्वया न भिन्नं परिपश्यामि त्वद्दृष्टे गणनायक शान्तिदं योगमासाद्य प्रसादात्ते न संशयः भक्तिं देहि गणाधीश परा त्वत्पादपद्मयोः कुरु मां गाणपत्यं त्वं प्रेमयुक्तं च ते पदे इत्युक्त्वा विररामाथ तं पुनर्गणपो वदत् मदीया भक्तिरत्यन्तं भविष्यति सदाचला एकदन्त उवाच न योगाचलनं क्वापि भविष्यति महामुने सदा योगीन्द्रपूज्यस्त्वं सर्वमान्यो भविष्यसि त्वया कृतमिदं स्तोत्रं शान्तियोगप्रदं भवेत् पठते शृण्वते चैव भोक्ते मोक्ते प्रदायकम् इत्युक्त्वा तस्य हृदये ययो लीलो गजाननः सदा हृदि गणेशानं पश्यति स्म मुनिः स्वयं
इत्याख्यानं नारदीयं कथितं ते प्रजापते शृणुयाद्य पठेद्वायाः सोऽपि सद्गतिमापनुयात्। ॐ श्री गणेशाय नमः। अथ श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवान् देवदेवेशा लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचम् यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदिति वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचम् सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालम् वा ये पठन्ति सदा नराः तेषाम् क्वापि भयम् नास्ति संग्रामे सङ्कटे गिरौ भूतवेतालदक्षोभिर्ग्रहैश्चापि न बाध्यते इदम् कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः यदेदम् कवचम् देवी दुर्लभम् भुवि मानवैः गोपनीयाम् प्रयत्नेन नाज्ञेयम् यस्य कस्यचित् तौ प्रेत्या महेशानि कवचम् कथते भूतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दसो विघ्नेशो देवता प्रकीर्तिता गम् बीजाम् शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। गणेशो मे शिरः पातु भालम् पातु गजाननः नेत्रे गणपतिः पातु गजकर्णश्रुतिम् मम कपोलो गणनाथस्तु घ्राणम् गन्धर्वपूजितः मुखम् मे सुमुखः पातु चिबुकम् गिरिजासुतः जिह्वाम् पातु गणक्रीडो दन्तान् लक्षदुर्मुखः वाचाम् विनायकः पातु कष्टम् पातु महोत्कटः स्कन्धो पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयम् मे गणपतिरुदरम् मे महोदरः नाभिगम्भीरहृदयः पृष्ठम् पातु सुरप्रियः कटिम् मे विकटः पातु गुह्यम् मे गुहिपूजितः उरु मे पातु कौमारम् जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः चरणो दुर्जयः पातुर्साङ्गम् गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठितः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राचाम् रक्षतु मां नित्यम् चिन्तामणिविनायकः आग्नेयाम् वक्रतुण्डो मे दक्षिणस्यामुमाश्रुतः नैऋत्याम् सर्वविघ्नेशः पातु नित्यम् गणेश्वरः प्रतीचाम् सिद्धिदः पातु वायव्याम् गजकर्णकः कौवेर्याम् सर्वसिद्धीशः ईशान्यामीशनन्दनः ऊर्ध्वम् विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यम् गजाननः रात्रो पातु गणक्रीडः सन्ध्यो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यम् गजाननः
सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयाम् धर्म चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी पठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापि विनिर्मुक्तो जायते भुवि मानवः यं यं कामयति नित्यं सुदुर्लभमनोरथम् तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोहनस्तम्भनाकर्षा मारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडा निवारणम् सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणम् धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिर्वद्धार्येद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरमन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन् महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाशं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च श्रीगणेशाय नमः। अथ श्रीगणेश हृदय कवचम् नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवाम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति सङ्ग्रामे सङ्कटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये
सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानम् रक्ताम्भोजस्वरूपं लसदरुढं सरोजाधिरूढं त्रिनेत्रम् पाशं चैवाङ्कुशं वा वरदम् अभयदं बाहुभिर्धारयन्तं शक्त्यायुक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। कवचां गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मदोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरो मे पातु कौमारं जानुनी च गणाधिपः जङ्घे जयप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गं मे गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्याम् उमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्याम् ईशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सन्ध्ययो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहान् दारान् पुत्रान् पौत्रान् सखीस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदः कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष
मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवी ग्रहपीडा निवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिद् अपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैः अभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदां पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च।